सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। गुरुगोविन्दसिंहस्य दिवङ्गतेः अनन्तरं सिक्खानां शक्तिः क्षीणतां गता। तेषु ऐक्यमपि विनष्टम्। ते 12 विभक्ताः जाताः। महाविपत्तिप्रसङ्गे ते सम्भूय विपदं सम्मुखीकुर्वन्ति स्म। तदनन्तरं तु लघून् विषयान् अधिकृत्य परस्परं सङ्घर्षं कुर्वन्ति स्म। 1730 वर्षे अमृतसरजनपदे बघेलसिंहनामकस्य जन्म जातम्। आबाल्यात् तस्य शौर्यप्रवृत्तिः। तारुण्ये सः एकस्य सिक्खदलस्य प्रमुखः जातः। तस्य सैन्यदले 12,000 अश्वारोहिणः आसन्। अन्येषाम् अपि सिक्खदलानां मैत्रीं सम्पाद्य सः अचिरात् एव स्वशक्तिं वर्धितवान्। 1775 वर्षे तेन यमुनानदीम् अतिक्रम्य गतम्। तस्य मुख्यः उद्देशः आसीत् देहलीस्थं रक्तदुर्गं वशीकरणीयम् इति। एतस्यामेव देहल्यां गुरुः तेगबहादुरः, बन्दाबहादुरः इत्यादयः हुतात्मानः जाताः आसन् इत्येतत् देहल्याः वशीकरणे तं बहुधा प्रेरयति स्म। यमुनाम् अतिक्रम्य आगतः अपि सः झटिति एव देहल्याः वशीकरणाय न उद्यतः। सेनायाः वर्धने, अन्येषां मैत्रीसम्पादने, व्यूहस्य आरचने च सः उद्यतः अभवत्। 1785 वर्षे तेन देहल्याः आक्रमणाय उद्यतम्। रामगढीयादलीयः जस्सासिंहः तस्य साहाय्याय आगतः। अतः बघेलसिंहस्य सेना 30,000 सैनिकमिता जाता। देहल्याः मुख्यद्वारं तु सुदृढम् आसीत्। अतः तेन मार्गेण देहल्याः प्रवेशः दुःशकः इति बघेलसिंहः जानाति स्म। सः अन्यस्य मार्गस्य अन्वेषणाय गुप्तचरान् नियोजितवान्। एकः गुप्तचरः वार्ताम् आनीतवान् यत् दुर्गस्य पृष्ठभागे भित्तिः क्वचित् दुर्बला अस्ति, ततः प्रवेशः शक्येत इति। बघेलसिंहस्य सेना तस्यां दिशि गता। तत्र अल्पेन एव श्रमेण दुर्गभित्तेः भञ्जनं कर्तुं शक्तम्। अन्तर्भागतः अधिकः विरोधः अपि न आगतः। तस्मात् अल्पे एव काले बघेलसिंहस्य सेना देहलीं प्राविशत्। शत्रुसैनिकान् संहरन्तः बघेलसिंहपक्षीयाः अग्रे गत्वा मुख्यद्वारस्य समीपे दुर्गस्य उपरि स्वध्वजं प्रतिष्ठापितवन्तः। मुगलशासकः शाह आलमः विशेषप्रतिरोधं विना एव स्वपराजयम् अङ्गीकृतवान्। एवं देहलीदुर्गं बघेलसिंहस्य अधीनं जातम्। चिरकाङ्क्षितः स्वप्नः यद्यपि साकारतां गतः, तथापि देहलीसिंहासने उपवेष्टुं न ऐच्छत् बघेलसिंहः। गुरुद्वाराणां संरक्षणं स्वस्य प्रमुखम् उद्देश्यं मन्यते स्म सः। तस्मात् दुर्गस्य संरक्षणाय 4,000 सैनिकान् नियोज्य मुगलराजमेव शासननिर्वाहकं परिकल्प्य सः 30,000 सैनिकान् पञ्जाबं प्रत्येव अनयत्। 1208 वर्षे तस्य देहावसानं जातम्। तावत्पर्यन्तं देहली सिक्खशासनाधीनमेव आसीत्। यद्यपि अल्पकालमेव स्यात्, तथापि मोगलान् पराजित्य देहल्याः दुर्गे सिक्खध्वजम् उड्डायितवतः बघेलसिंहस्य नाम इतिहासे चिरस्थायी वर्तते एव।